श्री बालानन्दगिरिस्वामिनः स्तुत्यष्टकम्। श्री बालानन्दमौण्ढास्थं स्वामिनं सद्गुरुं गिरिम् आनन्दाश्रमकल्पेशं यतीश्वरमहं भजे। नागनाथकृपाप्राप्तं महादेवस्य सन्निधौ श्रीकनकेश्वरी मातुः दयाप्राप्तं गुरुं भजे। बालानन्दयतिं वन्दे विरक्तं साधुसेविनं विशालहृदयं ध्याये भक्तानुग्रहकारकं। पञ्चाक्षरमहामन्त्रं बोधयन्तं यतीश्वरं श्रीरामानन्दगिर्याख्य स्वामिनः शिष्यमा भजे। सीताबाई सुपुत्रं श्रीसहादूजं च बालकं बालुं भक्तानुगं वन्दे बालानन्दयतीश्वरम्। सुग्रामे वर्जिडायां हि श्रीत्र्यम्बकेश्वरान्विते यज्ञे दैवांशसम्भूतो बालानन्दगुरुं भजे। पदयात्रामिषेणाहो पापभञ्जकसद्गुरुं श्रीक्षेत्रपञ्चकोशानां नागनाथशिवात्मकम्। शैववैष्णवनाथादि साधकाभेददर्शिनं भेदपङ्कोद्धृतं देवं बालानन्दगिरिं भजे। श्रीबालानन्दगिर्याख्य स्वामिनोष्टकमद्भुतम् अखण्डानन्दगिर्याख्य स्वामिनेरितमिष्टदम्। इति श्रीस्वामिनः श्रीबालानन्दगिरिसद्गुरोः स्तुत्यष्टकं सम्पूर्णम्। ओम नमः शिवाय। जय सद्गुरुदेव भगवान की जय।